ओं श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अवान्तरप्रकरणम् आत्मनेपदप्रकरणम् अस्माकं क्रमे गते पाठे सम्पन्नम्। अस्य प्रकरणस्य 22 अन्तिमः पाठः अस्माकं क्रमे प्रवृत्तः अभूत्। अत्र अस्मिन् पाठे अस्य प्रकरणस्य अन्तिमं सूत्रम् अस्माभिः पठितं विभाषोपपदेन प्रतीयमाने। सूत्रस्य अर्थः दृष्टः। स्वरितञ्यतः इत्यादि पञ्चसूत्र्या यदात्मनेपदं विहितं तत्समीपोच्चारितेन पदेन क्रियाफलस्य कर्तृगामित्वे द्योतिते वा स्यात्। वा स्यात् नाम आत्मनेपदविधानं वा स्यात् विकल्पेन स्यात् इति। तत्र क्रमशः स्वं यज्ञं यजति यजते वा, स्वं कटं करोति कुरुते वा, स्वं पुत्रम् अपवदति अपवदते वा, स्वं यज्ञं कारयति कारयते वा, स्वं व्रीहिं संयच्छति संयच्छते वा, स्वां गान् जानाति जानीते वा इति क्रमशः तत्र उदाहरणानि अस्माभिः अस्य सूत्रस्य सर्वाण्यपि दृष्टानि। अत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। स्वं यज्ञमिति स्वीयमित्यर्थः। अत्र स्वशब्देन एव फलस्य आत्मगामित्वात् स्वरितञ्यतः इति नित्यात्मनेपदस्य अनेन विकल्पः। स्वं यज्ञं कारयतीत्यत्र णिचश्च इत्यस्य अनेन विकल्पः। स्वं व्रीहिमिति अत्र समुदाङ्भ्यो यमः इत्यस्य अनेन विकल्पः। स्वाङ्गामिति अत्र अनुपसर्गाज्ञः इत्यस्यानेन विकल्पः इति। 22 अन्तिमः च अयम् आत्मनेपदप्रकरणस्य पाठः प्रवृत्तोऽभूत्। अधुना तावत् वयं तिङन्तभागेऽस्मिन् अग्रिमं तिङन्तसम्बद्धम् अवान्तरप्रकरणम् आरभामहे। अग्रे प्रकरणं भवति परस्मैपदप्रकरणं। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथम एष पाठः आरब्धो भवति। तत्र मूले कथयति ग्रन्थकारः, अथ तिङन्ते परस्मैपदप्रकरणम्। आत्मनेपदं किं भवति, परस्मैपदं च किं भवति इति तु वयं जानीमः। तिङ्क्षु आद्याः 9 परस्मैपदसंज्ञां भजन्ते, अपरे 9 आत्मनेपदसंज्ञां भजन्ते। तत्सर्वं वयं जानीमः, पठितमस्ति पूर्वम्। अतः व्याख्याता कथयति, अथ परस्मैपदव्यवस्थां निरूपयितुम् उपक्रमते। नाम एतावता आत्मनेपदव्यवस्था उक्ता, अधुना परस्मैपदव्यवस्थाविषये उच्यते। तस्याः व्यवस्थायाः निरूपणं कर्तुम् उपक्रमते, आरभते इति भावः। एवं खलु? ततः पठितं पूर्वम् एकं सूत्रम् अत्र स्मार्यते ग्रन्थकारेण। यथा आत्मनेपदप्रकरणे अपेक्षितं सूत्रद्वयं पूर्वं पठितं, तद्वद् प्रकृते अपि पूर्वं पठितमेकं सूत्रम् अधुना स्मार्यमाणं वर्तते। सम्यक्
शेषात् कर्तरि परस्मैपदम् व्याख्याता अपि इङ्गितं करोति शेषात् कर्तरि इति कथयति किमपि न कथयति किमर्थं कथनीयं यतः सर्वं पूर्वम् अस्मिन् एतत् सूत्रविषये सर्वं पूर्वं पठितं वर्तते खलु अतः किमर्थं कथनीयम् इत्येव अस्य अभिप्रायः तत्र शेषात् नाम तत्र अस्माभिः पठितं भवन्तः स्मरेयुः आत्मनेपदनिमित्तहीनात् धातोः परस्मैपदप्रत्ययो भवति इति एतावत् पर्यन्तं तत्र न केवलम् अनुदात्तङ्गितात्मनेपदं स्वरितञ्ञितः कर्तृविराये क्रियाफले इति वा ततः अग्रेपि आत्मनेपदप्रत्ययविधानाय यानि यानि सूत्राणि उक्तानि एतावत् पर्यन्तं च अस्माभिः यानि सूत्राणि पठितानि सम्यक् तेभ्यः आत्मनेपद प्रत्ययविधानं नाम तैः सूत्रैः आत्मनेपदप्रत्ययविधानं यदुक्तं तेभ्यः विधानेभ्यः यत् अन्यानि विधानानि नाम आत्मनेपदविधानाय निमित्तानि यानि न सन्ति तेषु निमित्तेषु सत्सु परस्मैपदप्रत्ययः एव भवति इति सुष्ठुतया अस्माभिः पूर्वं पठितम् उदाहरणाय अत्ति इति अदादिगणस्य पठितः धातुः अत्र स्मार्यते अत्ति इत्यपि भवितुमर्हति भवति इत्यपि भवितुमर्हति अद्भक्षणे इति धातुः सः आत्मने पदी धातुः नास्ति अर्थात् अनुदात्तेत नास्ति ङित् नास्ति स्वरितेत नास्ति ङित् नास्ति अतः अस्मात् परतः आत्मनेपदप्रत्ययः भवितुं नार्हति अतः प्रकृते परस्मैपदप्रत्यय एव भवति अत्ति अत्तः अदन्ति इत्यादीनि रूपाणि भवन्ति यानि च अस्माभिः पूर्वम् अदादिप्रकरणे सुष्ठुतया सूक्तान्येव समीचीनम् इति पठितं सूत्रम् एकमत्र स्मारितम् इदानीम् अग्रिमं सूत्रं वयमत्र पठामः अग्रे सूत्रं भवति व्याख्याता अपि कथयति मूलेपि समग्रं सूत्रम् उच्यमानं वर्तते व्याख्यात्रापि मूले तु अस्ति एव समग्रम् अनुपराभ्यां क्रियः अनुपराभ्याम् इति पञ्चम्यन्तं पञ्चमी विभक्तेः एकवचनान्तं क्षन्तव्यं द्विवचनान्तं भवति अनुश्च परा च अनुपरौ नैव अनुश्च पराश्च आकारान्तपुल्लिङ्गत्वं गृहीतुं शक्यते उपसर्गः खलु अयम् अतः अनुश्च पराश्च अनुपरौ विश्वपौ इतिवत् इतरेतरयोर्द्वन्द्वः अत्र भवति ताभ्याम् अनुपराभ्यां कृञः इति पञ्चम्यन्तं पञ्चमी विभक्तेः एकवचनान्तं भवति सम्यक् अग्रे कथयति परस्मैपदमिति शेषः परस्मैपदविधानं भवति कुतः तदा याति शेषात् कर्तरि परस्मैपदमित्यतः यतः आत्मनेपदप्रकरणे सर्वत्रापि अनुदात्तङ्गितात्मनेपदमित्यत्र उक्तम् आत्मनेपदमिति पदं सर्वत्रापि सम्बद्धं तद्वत् प्रकृतेपि शेषात् कर्तरि परस्मैपदमित्येतस्मात् सूत्रात् परस्मैपदमिति यत् पदं तस्य पदस्य अत्र सम्बन्धो भवति तस्य अनुवर्तनं प्रकृते भवति इति भावः एवं खलु ततः अग्रे व्याख्याता कथयति व्याख्यात्रा अग्रे विशेषः उच्यमानः वर्तते सत्यम् अग्रे यः प्रयोगः अस्ति ततः पूर्वमेव विशेषः उच्यमानः अस्ति मूले अपि व्याख्यात्रा कथयति ननु स्वरितञ्ञतः कर्तृविप्राये क्रियाफले इति आत्मनेपदस्य कर्तृगामिन्येव फले विधानात् अकर्तृगामिनि फले शेषात् कर्तृपरस्मैपदमिति परस्मैपदस्य सिद्धत्वात् किमर्थम् इदम् इत्यतः आह एवं खलु अनुपसर्गपूर्वकः क्रिया ञित् अस्ति एव खलु अतः स्वरितञ्ञतः कर्तृविप्राये क्रियाफले
कर्तृभिप्रायकं क्रियाफलं यदा भवति तदा आत्मनेपदं, पराभिप्रायकं क्रियाफलं यदा भवति तदा परस्मैपदम् इति खलु उच्यते। तर्हि प्रकृते तेनैव परस्मैपदत्वं सिद्धं। तर्हि इदं सूत्रं किमर्थं? किम् अनुपराभ्यां क्रियः इत्यतः कर्तृगेऽपि इति मूले पश्यन्तु। कर्तृगे अपि फले नाम कर्तृगामिनि फले सत्यपि कर्तृगामिनि क्रियाफले सत्यपि अनु उपसर्गपूर्वकात् क्रियधातुश्चेत् तस्मात् परस्मैपदप्रत्ययविधानमेव भवतु, आत्मनेपदविधानं न भवतु इत्येतदर्थम्। अपि च गन्धनादाविति मूले उक्तं गन्धनादौ च परस्मैपदार्थमिदं सूत्रं पठितं खलु पूर्वं व्याख्याता समारयति। गन्धनावक्षेपणसेवनसाहसिक्यप्रतीतनप्रकथनोपयोगेषु क्रियः, तत्र क्रियधातोः विशेषः खलु दृष्टः। गन्धनादयः अर्थाः गन्धनादीनाम् अर्थानां प्रसङ्गे अपि अनुपूर्वकः क्रियधातुश्चेत् परस्मैपदम् एव भवतु, तदर्थमपि अस्य सूत्रस्य अपेक्षा वर्तते इति भावः। सम्यक्। तत्र उदाह्रियते। अनुकरोति इति अनुपसर्गपूर्वकतया उदाहरणमस्ति। ततः उपसर्गपरतया अपि उदाहरणं भविष्यति। आदौ वयम् अनुपसर्गपूर्वकतया उदाहरणे रूपाणि क्रियापदानि सर्वेषु लकारेषु वदामः। अनुकरोति, अनुकुरुतः, अनुकुर्वन्ति, अनुकरोषि, अनुकुरुतः, अनुकुरुतः, अनुकरोमि, अनुकुर्वः, अनुकुर्मः। लिटि अनुचकार, अनुचक्रतुः, अनुचक्रुः, अनुचकर्थ, अनुचक्रतुः, अनुचक्र, अनुचकार, अनुचकर, अनुचक्रुव, अनुचक्रुम। लुटि अनुकर्ता, अनुकर्तारौ, अनुकर्तारः, अनुकर्तासि, अनुकर्तास्थः, अनुकर्तास्थ, अनुकर्तास्मि, अनुकर्तास्वः, अनुकर्तास्मः। लृटि अनुकरिष्यति, अनुकरिष्यतः, अनुकरिष्यन्ति, अनुकरिष्यसि, अनुकरिष्यत्थः, अनुकरिष्यथ, अनुकरिष्यामि, अनुकरिष्यावः, अनुकरिष्यामः। ततः लोटि अनुकरोतु, अनुकुरुतात्, अनुकुरुताम्, अनुकुर्वन्तु, अनुकुरु, अनुकुरुतात्, अनुकुरुतम्, अनुकुरुत, अनुकरवाणि, अनुकरवाव, अनुकरवाम। लङि अन्वकरोत्, अन्वकुरुताम्, अन्वकुर्वन्, अन्वकरोः, अन्वकुरुतम्, अन्वकुरुत, अन्वकरवम्, अन्वकुर्व, अन्वकुर्म। विधिलिङि अनुकुर्यात्, अनुकुर्याताम्, अनुकुर्युः, अनुकुर्याः, अनुकुर्यातम्, अनुकुर्यात, अनुकुर्याम्, अनुकुर्याव, अनुकुर्याम। आशीर्लिङि अनुक्रियात्, अनुक्रियासाम्, अनुक्रियासुः, अनुक्रियाः, अनुक्रियास्तम्, अनुक्रियास्त, अनुक्रियासम्, अनुक्रियास्व, अनुक्रियास्म। लुङि अन्वकार्षीत्, अन्वकार्ष्टाम्, अन्वकार्षुः, अन्वकार्षीः, अन्वकार्ष्टम्, अन्वकार्ष्ट, अन्वकार्षम्, अन्वकार्ष्व, अन्वकार्ष्म। लृङि अन्वकरिष्यत्, अन्वकरिष्यताम्, अन्वकरिष्यन्, अन्वकरिष्यः, अन्वकरिष्यतम्, अन्वकरिष्यत, अन्वकरिष्यम्, अन्वकरिष्याव, अन्वकरिष्याम इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे कः विचारः इति अग्रे विचारः पश्चात् आदौ परा करोति, परा उपसर्गपूर्वकतया अपि उदाहरणं भवति खलु, अतः तत् साधयामः। लटि परा करोति, परा कुरुतः, परा कुर्वन्ति, परा करोषि, परा कुरुथः, परा कुरुथ, परा करोमि, परा कुर्वः, परा कुर्मः। लिटि पराचकार, पराचक्रतुः, पराचक्रुः, पराचकर्थ, पराचक्रतुः, पराचक्र, पराचकार, पराचकर, पराचक्रुव, पराचक्रुम। लुटि पराकर्ता, पराकर्तारौ, पराकर्तारः, पराकर्तासि, पराकर्तास्थः, पराकर्तास्थ, पराकर्तास्मि, पराकर्तास्वः, पराकर्तास्मः। ततः
लृटि पराकरिष्यति पराकरिष्यतः पराकरिष्यन्ति पराकरिष्यसि पराकरिष्यत्थः पराकरिष्यथ पराकरिष्यामि पराकरिष्यावः पराकरिष्यामः लोटि पराकरोतु पराकुरुतात् पराकुरुतां पराकुर्वन्तु पराकुरु पराकुरुतात् पराकुरुतं पराकुरुत पराकरवाणि पराकरवाव पराकरवाम लङि पराकरोत् पराकुरुतां पराकुर्वन् पराकुरोः पराकुरुतं पराकुरुत पराकरवं पराकुर्व पराकुर्म विधिलिङि पराकुर्यात् पराकुर्यास्तां पराकुर्युः पराकुर्याः पराकुर्यास्तं पराकुर्यात क्षन्तव्यः पराकुर्यात् पराकुर्यातां पराकुर्युः पराकुर्याः पराकुर्यातं पराकुर्यात पराकुर्यां पराकुर्याव पराकुर्याम आशीर्लिङि पराक्रियात् पराक्रियास्तां पराक्रियासुः पराक्रियाः पराक्रियास्तं पराक्रियास्त पराक्रियासं पराक्रियास्व पराक्रियास्म लुङि पराकार्षीत् पराकार्ष्टां पराकार्षुः पराकार्षीः पराकार्ष्टं पराकार्ष्ट पराकार्षं पराकार्ष्व पराकार्ष्म लृङि पराकरिष्यत् पराकरिष्यतां पराकरिष्यन् पराकरिष्यः पराकरिष्यतं पराकरिष्यत पराकरिष्यं पराकरिष्याव पराकरिष्याम इमानि अत्र रूपाणि भवन्ति। ततः अग्रे पश्यामः मा भूतिति मूले कथयति कर्तरीत्येव शेषात् कर्तरि परस्मैपदम् इत्युक्तं खलु कर्तरि इत्येव नाम तस्मात् कर्तरि इति अनुवर्तते अपि च अनुपराभ्यां क्रियः इत्यनेन परस्मैपदविधानमिदं कर्तरिलकारे सत्येव भवति इति भावः नाम क्रिया कृधातोः कर्तरिलकारः विहितश्चेदेव भवति इति भावः एवं खलु कथयति मा भूदिति मूले उक्तं खलु भावकर्मणोर्मा भूतिति कथयति भावे कर्मणि लकारस्य भावे कर्मणि लकारस्य कर्तृगेऽपि फले तत्र चकारः योजनीयः भावे कर्मणि च लकारस्य नाम व्याख्यात्रा लिखितं तत्रापि सङ्गतिः कर्तुं शक्यते परन्तु स्पष्टतया अवगमनाय चकारः योजनीयः भावे कर्मणि च लकारस्य कर्तृगेऽपि फले परस्मैपदनिवृत्त्यर्थं तत्र अनुसारः योजनीयः मम टीकायां लुप्तः वर्तते निवृत्त्यर्थम् इत्यत्र निवृत्त्यर्थं कर्तरीत्यस्य अनुवृत्तिरिति भावः एवं खलु अतः तत्र अनुक्रियते एवं खलु इति भावविवक्षायाम् अथवा कर्मविवक्षायां तत्र आत्मनेपदप्रत्यय एव भवति इति कर्तरिति अनुवृत्तेः समीचीनम् एवम् अग्रे अत्र के विचाराः सन्ति तद्वयं पश्यामः तत्र काचित् चर्चा पूर्वम् अस्माकं कर्मवत् कर्मणा तुल्यक्रियः इति सूत्रमादाय प्रवृत्ता अणेरणौ यत्कर्मणौ चेत्सकृतानाध्यान इति सूत्रे तत्सम्बद्धा एव चर्चा अत्रापि करिष्यते यद्यपि तत्सूत्रं तु कर्मकर्तृतिङ्प्रकरणे अग्रे पठिष्यते विस्तरेण तत्र महान् विचारः भविष्यति तथापि प्रकृते अपि प्रकृतविचाराः यदि अवगन्तव्याः नाम अग्रे ये विचाराः क्रियमाणाः सन्ति तेषाम् अवगमनाय कर्मवत् कर्मणा तुल्यक्रिया इत्येतस्य शास्त्रस्य ईषद् अस्माकं स्मरणम् अथवा कार्यं किम् एतेन क्रियते तद्वा अस्माकं बुद्धौ भवेत् तत्सर्वं यदा अपेक्षितं भविष्यति प्रकृतिविचारे तदा वयं कथयिष्यामः तथा अवधानं तत्रापि कर्तव्यम् अस्तु व्याख्याता कथम् अग्रिमे विचारे अस्मान् प्रवेशयन् अस्ति इत्यदर्थं तमेव आदौ पठामः कथयति ननु
कर्तरी इत्यस्य अनुवृत्तावपि एवं खलु नाम कर्तरी इत्यस्य अनुवृत्तिः यदि स्वीक्रियते शेषात् कर्तरिपरस्मैपदमित्यतः चेदपि अनुक्रियते शब्दस्वयमेव इत्यत्र कर्मकर्तरी परस्मैपदं दुर्वारम् एवं खलु कर्मकर्तरी तत्रापि कर्मप्रयोगः एषः कर्मणि प्रयोगः एषः एवं खलु कर्मकर्तरि नाम कर्म एव कर्ता यत्र सम्पद्यते अग्रे वयं पठिष्यामः कर्मकर्तृप्रकरणम् इत्युक्तं खलु तत्र कर्म यद् भवति तदेव कर्तृरूपेण प्रयुज्यते इदानीम् एतदेव यथा व्याख्यात्रा सारल्येन उदाहरणम् उच्यमानमस्ति किम् अनुक्रियशब्दस्वयमेव एवं खलु एतद् वस्तुतः अत्र कर्म यथा अस्ति तस्य कर्मणः कर्मत्वेन यदा प्रयोगः क्रियते तदा कथं वाक्यं भवेत् शब्दम् अनुकरोति कश्चन देवदत्तादिः शब्दम् अनुकरोति परन्तु प्रकृते अनुक्रियते शब्दस्वयमेव इति प्रकृते नाम शब्दम् अनुकरोति इत्यत्र शब्दः कर्म आसीत् द्वितीयान्ततया यः श्रूयते सः प्रकृते स एव शब्दः प्रकृते कर्मभूतः यः आसीत् सः कर्तृत्वेन उपयुज्यते कर्मवत् कर्मणा तुल्यक्रियः नाम एतादृशी व्यवस्था तद् विवक्षया भवति तद् अग्रे कर्तृतिङ् प्रकरणे वदिष्यते तत्र वक्ष्यते यदा सौकर्यातिशयं द्योतयितुं कर्तृव्यापारः न विवक्ष्यते तदा कारकान्तराण्यपि कर्तृसंज्ञां लभन्ते इति अस्ति तद् वयम् अग्रे पठिष्यामः एवं खलु कथयति कर्मकर्तरि परस्मैपदं दुर्वारम् अत्रापि तर्हि परस्मैपदत्वं स्यात् खलु क्व अनुक्रियते शब्दस्वयमेव तर्हि अत्रापि कुतः अनुकरोति शब्दस्वयमेव अत्रापि अनुपसर्गपूर्वकात् कृधातोः परस्मैपदप्रत्यये एव खलु स्यात् इत्याशङ्क्याः किं न चेति मूले पश्यामश्चेत् न चैवम् अपि कर्मकर्तरिप्रसङ्गः अनुक्रियते शब्दस्वयमेव इत्यत्र शब्दः कर्मकर्तृभूतः तत्सर्वं कथं भवति तद् इतोपि विस्तरेण नाम अत्र अस्माभिः कर्मवत्कर्मणातुल्यक्रियः इत्यत्र पठनीयं वर्तते यद्यपि कर्मवत्कर्मणातुल्यक्रियः इत्यनेन कर्मकर्तृरूपेण उक्तः इति नास्ति तद् विवक्षाधीनं भवति तदग्रे पठिष्यामः वयम् उक्तमेव खलु मया यदा सौकर्यातिशयं द्योतयितुं कर्तृव्यापारो न विवक्ष्यते तदा कारकान्तराण्यपि कर्तृसंज्ञां लभन्ते तर्हि प्रकृते कर्मकारकं यद् वर्तते तस्य कर्मकारकं यद् वर्तते तस्य कर्तृत्वम् अत्र भवति नाम कर्मकर्ता अस्ति अत्र शब्दः तर्हि तत्रापि अस्तु कीदृशोपि वा कीदृशोपि कर्ता स्यात् अस्ति तु कर्ता एव खलु अतः कर्तरिलकारः अत्र भवेत् इति कृत्वा प्रकृते अनुपराभ्यां क्रियः इत्यनेन परस्मैपदत्वं खलु स्यात् इति परन्तु तथा न तदेव कथयति न चेति मूले न चैवमपि कर्तरिप्रसङ्गः इति व्याख्याता बोधयति एतद् एवमपि कर्तरि इत्यस्य अनुवृत्तावपि कर्मकर्तरि आत्मनेपदप्रसङ्गः शङ्क्यः इत्यर्थः नाम अत्र कथमात्मनेपदं क्व अनुक्रियते शब्दस्वयमेव अनुक्रियते इति आत्मनेपदं कथम् अत्र आत्मनेपदं न भवेत् परस्मैपदमेव भवेत् इत्येवं रीत्या प्रकृते शङ्का न कर्तव्या एवं खलु अग्रे कथयति कुत इत्यतः आह किमर्थं कथयति कार्यातिदेशेति मूले उक्तं खलु किं कार्यातिदेशपक्षस्य मुख्यतया
तत्र कर्मवत् कर्मणा तुल्यक्रियः इति आत्मनेपदेन परेण अस्य बाधात् एतदवगन्तव्यमस्ति अत्र मुख्यतया। यावच्छक्यम् अवगन्तुं यत्नं कुर्मः, विस्तरेण तु अग्रे पठिष्यते, तद् ज्ञातमेव खलु। इदानीम् अत्र कर्मवत् कर्मणा तुल्यक्रियाः इत्येतस्य सूत्रस्य अवगमनम् ईषदपेक्षितम्। ईषद् नाम सामान्यतः सूत्रं, सूत्रार्थः एतावत्तु अपेक्षितमेव। कर्मस्थया क्रियया तुल्यक्रियः कर्ता कर्मवत् स्यात्। एवं खलु। नाम कर्मस्था या क्रिया, तया क्रियया तुल्यक्रियः यः कर्ता। इदानीम् अनुक्रियशब्दस्वयम् इत्यत्र यः शब्दः वर्तते सः कर्मकर्ता खलु। कर्मणि या क्रिया आसीत् तया क्रियया तुल्या क्रिया अस्यापि कर्तुः वर्तते। कस्य? शब्दस्य। अतः अयं कर्ता कर्मवत् भवति। अतिदेशः अस्ति अयम्। अयं कर्ता कर्मवत् भवति। तत्र भवन्तः स्मरेयुः पूर्वत्रासिद्धम् इत्यत्र अस्माभिः कार्यातिदेशविषये शास्त्रातिदेशविषये च पठितम्। नाम अतिदेशसूत्रेषु अथवा अतिदेशसूत्रैः यत्र यत्र अतिदेशो विधीयते तत्र कार्यातिदेशः विधेयो वा अथवा शास्त्रातिदेशः विधेयो वा इति चेत् कार्यातिदेशः एव विधीयते, शास्त्रातिदेशः न विधीयते। तत्र शास्त्रातिदेशे विहिते सति अनिष्टापत्तयः भवन्ति। तासु अनिष्टापत्तिषु काश्चन अनिष्टापत्तयः अस्माभिः पूर्वं दृष्टाः, श्रुताः, परन्तु व्याख्यायामेव। मूलेपि क्वचित् श्रुतम् इति स्मरन् अस्मि अहं। प्रायः मनोरथ इति प्रयोगवेलायां, पूर्वत्रासिद्धम् इत्यत्र न, तत्सम्बद्धः एव विचारः। मनोरथ इत्यत्र साधनवेलायां कार्यातिदेशचर्चा शास्त्रातिदेशचर्चा विहिता। सम्यक्। तर्हि प्रकृतिः किमुच्यते? नाम कर्मस्थया क्रियया तुल्यक्रियः कर्ता कर्मवत् स्यात् इति खलु उच्यते। तर्हि अत्र कार्यातिदेशपक्षः यः अस्ति खलु, सः स्वीक्रियते। कार्यातिदेशपक्षस्वीकारेण प्रकृते अनुपराभ्यां क्रियः इत्यनेन कर्मकर्तरि परस्मैपदं न भवति, परन्तु आत्मनेपदमेव भवति इति विषयः अत्र युक्त्या उच्यमानः वर्तते। तदेव व्याख्याता कथित कार्यातिदेशस्येति। मूले पङ्क्तिं सर्वां पठित्वा गच्छामः। कार्यातिदेशपक्षस्य मुख्यतया तत्र कर्मवत् कर्मणा इति आत्मनेपदेन परेण अस्य बाधात् इति। एवं खलु व्याख्याता कथित। तत्र कर्मकर्तरि कर्मवत् कर्मणा तुल्यक्रियः इति आत्मनेपदेन परेण अस्य परस्मैपदस्य बाधात् इत्यन्वयः। यद्यपि कर्मवत् कर्मणा तुल्यक्रियः इत्यनेन इति सूत्रं तु तृतीयाध्यायस्य प्रथमपादस्थं सूत्रं वर्तते। एतेन साक्षात् आत्मनेपदविधानं भवति इति नोच्यते, परन्तु एतेन कर्मवद्भावः क्रियते। नाम कर्मणि यानि कार्याणि विहितानि सूत्रैः तानि कार्याणि एतेन अतिदिश्यन्ते खलु। कर्मकर्तुः प्रसङ्गे कर्मस्थः क्रिया तुल्यक्रियः कर्ता, नाम सः कर्मकर्ता एव अस्ति। तद् अग्रे विस्तरेण पठिष्यति इत्युक्तं खलु। कर्मवत् स्यात् इत्युच्यते। नाम कर्मवद् भावः नाम अत्र कर्मणि यानि कार्याणि, कार्यातिदेशपक्षं यदि स्वीकुर्मः, कर्मणि यानि कार्याणि उक्तानि सन्ति तानि कार्याणि प्रकृते भवेयुः इति भावः। अतः कर्मवद्भावः यदा जातः तर्हि कर्मवद्भावे सति कर्मणि कानि कार्याणि विहितानि सन्ति? भावकर्मणोः। कर्मणि आत्मनेपदविधानम् उक्तं वर्तते। अतः प्रकृतेपि कर्मणि किं क्व अनुक्रियते शब्दस्वयमेव प्रकृते
भावकर्मणोः इत्यनेन सूत्रेण आत्मनेपदविधानमेव भवति। यद्यपि भावकर्मणोः इति शास्त्रम् अनुपराभ्यां क्रियः इति शास्त्रात् पूर्वं वर्तते, तथापि अतिदेशविधायकम् इदं यत् सूत्रं वर्तते, किं कर्मवत् कर्मणा तुल्यक्रियः, एतदतिदेशविधायकसूत्रं तु परत्वं भजते अनुपराभ्यां क्रियः इत्येतस्मात् एतेन अतिदेशेन पुनः इदानीं कर्मणि यत् कार्यं वर्तते भावकर्मणः तत् कार्यम् अत्र प्रापितं, तस्य परत्वं सम्पन्नम्। अधुना परत्वं सम्पन्नम् इति कृत्वा इदानीम् अनुपराभ्यां क्रियः इत्यनेन उक्तं परस्मैपदत्वं बाधितं भवति, आत्मनेपदप्रत्यय एव भवति इति भावः। सम्यक् इति सरलतया वक्तुं मया कार्यातिदेशपक्षे मूले या पङ्क्तिः उक्ता वर्तते समाधानपरतया, नाम परस्मैपदं कथं वारणीयं कर्मकर्तरि, तस्य निवारणार्थं सरलतया मया मूलस्य व्याख्यानं कृतम्। इदानीं व्याख्याता अग्रे किं कथयन् अस्ति इति पश्यामः। कथयति, ननु कर्मणि यच्छास्त्रं तत् कर्मवत् कर्मणा तुल्यक्रियः इति कर्मकर्तरि अतिदिश्यते। शास्त्रादेशपक्षे विचारः क्रियमाणः अस्ति, कार्यादिदेशपक्षे अस्माभिः विचारितं खलु। कर्मणि यत् शास्त्रं तत् कर्मवत् कर्मणा तुल्यक्रियः इति कर्मकर्तरि अतिदिश्यते। तथा च अत्र कर्मकर्तरि भावकर्मणोः इति आत्मनेपदशास्त्रम् इह प्राप्तं। सम्यक्। तस्य च परत्वाभावात्, तस्य तु परत्वं नास्ति, तत्तु पूर्वत्वं भजते, किम् अनुपराभ्यां क्रियः इत्येतस्य अपेक्षया तस्य तु परत्वं नास्ति खलु। कथयति, अनुपराभ्यां क्रियः इत्यनेन कथं बाधः स्यात् खलु। नाम इत्यनेन सूत्रेण प्रकृते यत् परस्मैपदत्वं विधीयमानं वर्तते तस्य आत्मनेपदविधानद्वारा भावकर्मणः इत्यनेन कथं बाधः स्यात् इति पङ्क्तेः आशयः। इत्यतः कार्यातिदेशपक्षस्य मुख्यतयेति, सा पङ्क्तिः अस्माभिः पठिता एव। कार्यातिदेशपक्षस्य मुख्यतया नाम भोः शास्त्रादिदेशः नाचर्यते, अत्र कार्यातिदेशः एव अस्ति। कार्यातिदेशस्य मुख्यतया तत्र कर्मवत् कर्मणा तुल्यक्रियः इति आत्मनेपदस्य परेण बाधः। तत्र व्याख्याता कथयति, शास्त्रातिदेशस्य कार्यातिदेशार्थतया कार्यातिदेशस्य एव मुख्यत्वं। नाम शास्त्रातिदेशः यदि क्रियते अपि तर्हि तेनापि किं शास्त्रातिदेशं कृत्वा तदनन्तरं कार्यमेव खलु कर्तव्यं। शास्त्रस्य अतिदेशस्यापि फलं किं कार्यविधानमिति फलं खलु। अतः अग्रे कथयति, ततश्च कर्मवत् कर्मणा इत्यनेन कर्मणि विहितम् आत्मनेपदं, नाम कर्मवत् कर्मणा इत्यनेन कथं विहितं, कार्यातिदेशविधानद्वारा विहितं। कार्यातिदेशविधानेन भावकर्मणः इति यदत्र आनीतम् इति भावः कर्मकर्तरि विधीयते, एवं खलु। कथयति, तस्य च परत्वात्, नाम कर्मवत् कर्मणा तुल्यक्रियः इत्यस्य परत्वमस्ति एव खलु। आत्मनेपदेन अनुपराभ्यां क्रियते परस्मैपदं कर्मकर्तरि बाधमर्हति इति भावः। कर्मकर्तरि तस्य बाधो भवति, तत्र तन्न प्रवर्तते इति भावः। अतः तत्र अनुक्रियते शब्दस्वयमेव इत्यत्र आत्मनेपदविधानमेव भावकर्मणोः इत्यनेन भवति इति भावः। इदानीं शास्त्रादिदेशपक्षे सङ्गतिः कर्तुं शक्यते वा न वा इति अग्रे उच्यमानं वर्तते। पश्यामः। कथयति, कर्मवत् कर्मणा तुल्यक्रियः इत्यत्र शास्त्रादिदेशम् अभ्युपगम्याः, नाम शास्त्रादिदेशं यदि कुर्मः तर्हि अनिष्टता वर्तते वा, अथवा किञ्चन उपायान्तरमत्र आश्रयितुं शक्यते वा आत्मनेपदप्रत्ययस्य विधानाय एव। किमाह शास्त्रादिदेशपक्षे द्विती। कथयति, अनुपराभ्यां क्रियः इत्यत्र कर्तरिकर्मव्यतिहारे इत्यस्मात् एकं कर्तृग्रहणमनुवर्तते। मूले आदौ पङ्क्तिं पठामः। किं शास्त्रादिदेशपक्षे तु कर्तरिकर्म इति शेषात् इत्यतश्च कर्तृग्रहणद्वयमनुवर्त्य कर्तैव यः कर्ता न तु कर्मकर्ता तत्रेति व्याख्येयं। नाम तत्रैव परस्मैपदविधानम् एवं खलु। तत्र कर्ता शुद्धः कर्ता यत्र वर्तते
यः पूर्वं कर्म आसीत् अनन्तरं कर्ता सम्पन्नः, तादृशः कर्ता अत्र न स्वीक्रियते। क्व न स्वीक्रियते? शेषात् कर्तरि परस्मैपदम् इत्यत्र न स्वीक्रियते इति भावः। एवं खलु? अग्रे कथयति व्याख्याता। अनुपराभ्यां क्रियः इत्यत्र कर्तृकर्मव्यतिहारे इत्यस्मात् एकं कर्तृग्रहणमनुवर्तते, तथा शेषात् कर्तृपरस्मैपदम् इत्यस्मात् द्वितीयं कर्तृग्रहणमनुवर्तते। तथा च स्वभावतः एव यः कर्ता न तु विवक्षाधीनः कर्मकर्ता, तथाविधकर्तर्येव, नाम कर्मकर्ता विवक्षाधीनः कर्ता वर्तते। तत्र तद् मया पूर्वमपि उक्तमेव, तद् विवक्षया भवति, तदर्थं किमपि सूत्रमिति नास्ति। विस्तरस्तु कर्मकर्तृप्रकरणे स्फुटीभविष्यति। कथयति न तु विवक्षाधीनः कर्मकर्ता तथाविधकर्तर्येव अनुपराभ्यां क्रियः इति परस्मैपदमिति लभ्यते। एवञ्च कर्मकर्तरि नास्य प्रवृत्तिरित्यर्थः। एवं खलु? इति कर्तृपदद्वयेन, नाम कर्ता एव कर्ता, नाम शुद्धः कर्ता एव कर्ता, शुद्धः कर्ता एव स्वीकर्तव्यः। तस्मिन् कर्तरि यत्र लकारः तत्रैव अनुपराभ्यां क्रियः इत्यनेन परस्मैपदविधानम्। यत्तु कर्मकर्ता पश्चात् सम्पन्नम्, अथवा यः कर्मत्वेन पूर्वमासीत् पश्चात् कर्तृत्वेन सम्पन्नः, सः कर्ता अत्र आत्मनेपदविधानाय न स्वीक्रियते इति कृत्वा शास्त्रादिदेशपक्षे अपि अत्र सङ्गतिः अभूत् इति विशिष्टः विचारः अत्र उक्तः। यद्यपि अस्य अवगमनाय ग्रन्थकारेण कर्मवत् कर्मणा तुल्यक्रियः इति विषयः आदौ बोधनीयः भवेत्, परन्तु तदेव वयं साक्षात् कौमुदीं यदि पठन्तः स्मः तर्हि आचार्यः श्रोतव्यः भवति, सः आदौ बोधयति। अथवा इतः पूर्वं प्रथमावृत्तिः लघुकौमुदी वा इत्यादयः ग्रन्थाः पठनीयाः भवन्ति, नाम आधारभूताः विषयाः अस्माभिः ज्ञातव्याः भवन्ति इति भावः। एवं खलु? इति एतावान् विशेषः अनुपराभ्यां क्रियः इति सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं करोति अभिप्रति। मूले पश्यामश्चेत् सूत्रं भवति अभिप्रत्यतिभ्यः क्षिपः इति। सूत्रे द्वे पदे भवतः अभिप्रत्यतिभ्यः इति पञ्चम्यन्तं, पञ्चमी विभक्तेः बहुवचनान्तं भवति। क्षिपः इति च इत्यपि पञ्चम्यन्तमेव भवति, परन्तु एकवचनान्तम्। अभिश्च प्रतिश्च अतिश्च अभिप्रत्यतयः तेभ्यः अभिप्रत्यतिभ्यः, एवम् इतरेतरयोगद्वन्द्वः अत्र अवगन्तव्यः। शेषात् कर्तरि परस्मैपदम् इत्यतः परस्मैपदमिति अनुवर्तते। व्याख्याता कथयति परस्मैपदमिति शेषः, नाम सूत्रार्थः सरल एव इति कृत्वा मूले नोक्तः। अभिप्रति अथवा अति एभ्यः परतः क्षिप् इति धातुः वर्तते यदि, तर्हि तत्र तस्मात् परस्मैपदविधानं वक्तव्यं, परस्मैपदविधानं कर्तव्यम् इति भावः। तत्र अग्रे क्षिपप्रेरणे इति मूले धातुः स्वीक्रियमाणः वर्तते। क्षिपप्रेरणार्थकः धातुः तौदादिकोऽपि वर्तते, दैवादिकोऽपि वर्तते। स्वरितेदिति, नाम अयं धातुः स्वरितेत् वर्तते कथयति। ततश्च कर्तृगामिनि फले आत्मनेपदे प्राप्ते अनेन तत्रापि परस्मैपदमिति भावः।
तत्रापि परस्मैपदत्वमेव भवति इति। एवं खलु शविकरणः अत्र अयं धातुः गृहीतः अभिक्षिपति। सम्यक् रूपाणि वदामः। अभिक्षिपति अभिक्षिपतः अभिक्षिपन्ति अभिक्षिपसि अभिक्षिपत्थः अभिक्षिपतः अभिक्षिपामि अभिक्षिपावः अभिक्षिपामः लिटि। अभिचिक्षेप अभिचिक्षिपतुः अभिचिक्षिपुः अभिचिक्षेपिथ अभिचिक्षिपथुः अभिचिक्षिप अभिचिक्षेप अभिचिक्षिपिव अभिचिक्षिपिम लुटि। क्षेप्ता क्षेप्तारौ क्षन्तव्यः। अभिक्षेप्ता अभिक्षेप्तारौ अभिक्षेप्तारः अभिक्षेप्तासि अभिक्षेप्तास्थः अभिक्षेप्तास्थ अभिक्षेप्तास्मि अभिक्षेप्तास्वः अभिक्षेप्तास्मः लृटि। अभिक्षेप्स्यति अभिक्षेप्स्यतः अभिक्षेप्स्यन्ति अभिक्षेप्स्यसि अभिक्षेप्स्यथः अभिक्षेप्स्यथ अभिक्षेप्स्यामि अभिक्षेप्स्यावः अभिक्षेप्स्यामः लोटि। अभिक्षिपतु अभिक्षिपतात् अभिक्षिपताम् अभिक्षिपन्तु अभिक्षिप अभिक्षिपतात् अभिक्षिपतम् अभिक्षिपत अभिक्षिपाणि अभिक्षिपाव अभिक्षिपाम लङि। अभ्यक्षिपत् अभ्यक्षिपताम् अभ्यक्षिपन् अभ्यक्षिपः अभ्यक्षिपतम् अभ्यक्षिपत अभ्यक्षिपम् अभ्यक्षिपाव अभ्यक्षिपाम विधिनिङि। अभिक्षिपेत् अभिक्षिपेताम् अभिक्षिपेयुः अभिक्षिपेः अभिक्षिपेतम् अभिक्षिपेत अभिक्षिपेयम् अभिक्षिपेव अभिक्षिपेम आशीर्लिङि। अभिक्षिप्यात् अभिक्षिप्यास्ताम् अभिक्षिप्यासुः अभिक्षिप्याः अभिक्षिप्यास्तम् अभिक्षिप्यास्त अभिक्षिप्यासम् अभिक्षिप्यास्व अभिक्षिप्यास्म लुङि। अभ्यक्षैप्सीत् अभ्यक्षैप्ताम् अभ्यक्षैप्सुः अभ्यक्षैप्सीः अभ्यक्षैप्तम् अभ्यक्षैप्त अभ्यक्षैप्सम् अभ्यक्षैप्स्व अभ्यक्षैप्स्म सम्यक्। ततः लृङि। अभ्यक्षेप्स्यत् अभ्यक्षेप्स्यताम् अभ्यक्षेप्स्यन् अभ्यक्षेप्स्यः अभ्यक्षेप्स्यतम् अभ्यक्षेप्स्यत अभ्यक्षेप्स्यम् अभ्यक्षेप्स्याव अभ्यक्षेप्स्याम सम्यक्। अन्यदपि उदाहरणद्वयमत्र सम्भवति, तद् मूलेन दत्तमस्ति, अस्माभिः उच्येत। व्याख्याता कथयन् अस्ति प्रतिक्षिपति अतिक्षिपति इत्यप्युदाहार्यम्। अतः आदौ प्रतिक्षिपति इत्यादीनि रूपाणि वदामः। प्रतिक्षिपति प्रतिक्षिपतः प्रतिक्षिपन्ति प्रतिक्षिपसि प्रतिक्षिपथः प्रतिक्षिपथः प्रतिक्षिपामि प्रतिक्षिपावः प्रतिक्षिपामः लिटि। प्रतिचिक्षेप प्रतिचिक्षिपतुः प्रतिचिक्षिपुः प्रतिचिक्षेपिथ प्रतिचिक्षिपथुः प्रतिचिक्षिप प्रतिचिक्षेप प्रतिचिक्षिपिव प्रतिचिक्षिपिम लुटि। प्रतिक्षेप्ता प्रतिक्षेप्तारौ प्रतिक्षेप्तारः प्रतिक्षेप्तासि प्रतिक्षेप्तास्थः प्रतिक्षेप्तास्थ प्रतिक्षेप्तास्मि प्रतिक्षेप्तास्वः प्रतिक्षेप्तास्मः लुटि। प्रतिक्षेप्स्यति प्रतिक्षेप्स्यतः प्रतिक्षेप्स्यन्ति प्रतिक्षेप्स्यसि प्रतिक्षेप्स्यथः प्रतिक्षेप्स्यथ प्रतिक्षेप्स्यामि प्रतिक्षेप्स्यावः प्रतिक्षेप्स्यामः लोटि। प्रतिक्षिपतु प्रतिक्षिपतात् प्रतिक्षिपताम् प्रतिक्षिपन्तु प्रतिक्षिप प्रतिक्षिपतात् प्रतिक्षिपतम् प्रतिक्षिपत प्रतिक्षिपाणि प्रतिक्षिपाव प्रतिक्षिपाम लङि। प्रत्यक्षिपत् प्रत्यक्षिपताम् प्रत्यक्षिपन् प्रत्यक्षिपः प्रत्यक्षिपतम् प्रत्यक्षिपत प्रत्यक्षिपम् प्रत्यक्षिपाव प्रत्यक्षिपाम विधिः। प्रतिक्षिपेत् प्रतिक्षिपेताम् प्रतिक्षिपेयुः प्रतिक्षिपेः प्रतिक्षिपेतम् प्रतिक्षिपेत प्रतिक्षिपेयम् प्रतिक्षिपेव प्रतिक्षिपेम आशीर्लिङि। प्रतिक्षिप्यात् प्रतिक्षिप्यास्ताम् प्रतिक्षिप्यासुः प्रतिक्षिप्याः प्रतिक्षिप्यास्तम् प्रतिक्षिप्यास्ता प्रतिक्षिप्यासम् प्रतिक्षिप्यास्व प्रतिक्षिप्यास्म लुङि। प्रत्यक्षैप्सीत् प्रत्यक्षैप्स्ताम् प्रत्यक्षैप्ताम् प्रत्यक्षैप्सुः प्रत्यक्षैप्सीः प्रत्यक्षैप्तम् प्रत्यक्षैप्ता प्रत्यक्षैप्सम् प्रत्यक्षैप्स्व प्रत्यक्षैप्स्म लृङि। प्रत्यक्षेप्स्यत् प्रत्यक्षेप्स्यताम् प्रत्यक्षेप्स्यन् प्रत्यक्षेप्स्यः प्रत्यक्षेप्स्यतम् प्रत्यक्षेप्स्यत प्रत्यक्षेप्स्यम् प्रत्यक्षेप्स्याव प्रत्यक्षेप्स्याम। अनिट् खलु धातुः अयम् एवम्, अतः इटः श्रवणं न भवति। अस्तु,
अग्रे अतिक्षिपति इत्यपि कथयति व्याख्याता। सूत्रेपि अयं धातुः अस्ति, अतः रूपाणि वदामः। अतिक्षिपति, अतिक्षिपतः, अतिक्षिपन्ति, अतिक्षिपसि, अतिक्षिपथः, अतिक्षिपथः, अतिक्षिपामि, अतिक्षिपावः, अतिक्षिपामः। लिडि अतिचिक्षेप, अतिचिक्षिपतुः, अतिचिक्षिपुः, अतिचिक्षेपिथ, अतिचिक्षिपत्थुः, अतिचिक्षिपा, अतिचिक्षेप, अतिचिक्षिपिव, अतिचिक्षिपिमा। लुटि अतिक्षेप्ता, अतिक्षेप्तारौ, अतिक्षेप्तारः, अतिक्षेप्तासि, अतिक्षेप्तास्थः, अतिक्षेप्तास्था, अतिक्षेप्तास्मि, अतिक्षेप्तास्वः, अतिक्षेप्तास्मः। लृटि अतिक्षेप्स्यति, अतिक्षेप्स्यतः, अतिक्षेप्स्यन्ति, अतिक्षेप्स्यसि, अतिक्षेप्स्यथः, अतिक्षेप्स्यथ, अतिक्षेप्स्यामि, अतिक्षेप्स्यावः, अतिक्षेप्स्यामः। लृटि नैव लृटि उक्तानि खलु। लोटि अतिक्षिपतु, अतिक्षिपतात्, अतिक्षिपताम्, अतिक्षिपन्तु, अतिक्षिप, अतिक्षिपतात्, अतिक्षिपतम्, अतिक्षिपत, अतिक्षिपाणि, अतिक्षिपाव, अतिक्षिपाम। लङि अत्यक्षिपत्, अत्यक्षिपताम्, अत्यक्षिपन्, अत्यक्षिपः, अत्यक्षिपतम्, अत्यक्षिपत, अत्यक्षिपम्, अत्यक्षिपाव, अत्यक्षिपाम। विधिलिङि अतिक्षिपेत्, अतिक्षिपेताम्, अतिक्षिपेयुः, अतिक्षिपेः, अतिक्षिपेतम्, अतिक्षिपेत, अतिक्षिपेयम्, अतिक्षिपेव, अतिक्षिपेम। आशीलिङि अतिक्षिप्यात्, अतिक्षिप्यास्ताम्, अतिक्षिप्यासुः, अतिक्षिप्याः, अतिक्षिप्यास्तम्, अतिक्षिप्यास्त, अतिक्षिप्यासम्, अतिक्षिप्यास्व, अतिक्षिप्यास्म। लुङि अत्यक्षैप्सीत्, अत्यक्षैप्सताम्, क्षन्तव्य अत्यक्षैप्ताम्, अत्यक्षैप्सुः, अत्यक्षैप्सीः, अत्यक्षैप्तम्, अत्यक्षैप्त, अत्यक्षैप्सम्, अत्यक्षैप्स्व, अत्यक्षैप्स्म। लृङि अत्यक्षेप्स्यत्, अत्यक्षेप्स्यताम्, अत्यक्षेप्स्यन्, अत्यक्षेप्स्यः, अत्यक्षेप्स्यतम्, अत्यक्षेप्स्यत, अत्यक्षेप्स्यम्, अत्यक्षेप्स्याव, अत्यक्षेप्स्याम। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रे सूत्रं भवति प्राद्वहः। मूले व्याख्यायाञ्च सूत्रम् उक्तम्। प्रात् इति पञ्चम्यन्तं भवति, पञ्चमीविभक्तेः एकवचनान्तं भवति। वहः इत्यपि पञ्चम्यन्तं भवति। शेषात् कर्तरिपरस्मैपदमित्यतः परस्मैपदमित्यनुवर्तते। व्याख्याता कथयति प्रपूर्वात् वहेः परस्मैपदमित्यर्थः। एवं खलु। कथयति वहेः स्वरितत्वात् कर्तरिगामिन्यात्मनेपदे प्राप्ते तत्राप्यनेन परस्मैपदम्। एवं खलु। अतः तत्र रूपं ददाति। प्रवहति रूपाणि वदामः, ततः अग्रिमं सूत्रं प्रवेक्ष्यामः। प्रवहति, प्रवहतः, प्रवहन्ति, प्रवहसि, प्रवहथः, प्रवहथ, प्रवहामि, प्रवहावः, प्रवहामः। लिटि प्रोवाह, प्रोहतुः, प्रोहुः, प्रोवहित, प्रोवहिथ, प्रोहथुः, प्रोह, प्रोवाह, प्रोवह, प्रोहिव, प्रोहिम। लुटि प्रवोढा, प्रवोढारौ, प्रवोढारः, प्रवोढासि, प्रवोढास्थः, प्रवोढास्थ, प्रवोढास्मि, प्रवोढास्वः, प्रवोढास्मः। लृटि प्रवक्ष्यति, प्रवक्षतः, प्रवक्ष्यन्ति, प्रवक्ष्यसि, प्रवक्षथः, प्रवक्षथ, प्रवक्ष्यामि, प्रवक्ष्यावः, प्रवक्ष्यामः। लोटि प्रवहतु, प्रवहतात्, प्रवहतां, प्रवहन्तु, प्रवह, प्रवहतात्, प्रवहतं, प्रवहत, प्रवहाणि, प्रवहाणि, प्रवहाव, प्रवहाम। उपसर्गस्थान्निमित्तात् परतः णत्वं स्यात् वा इति द्रष्टव्यम्। लङि प्रावहत्, प्रावहतां, प्रावहन्, प्रावहः, प्रावहतं, प्रावहत, प्रावहं, प्रावहाव, प्रावहाम। विधिलिङि प्रवहेत्, प्रवहेतां, प्रवहेयुः, प्रवहेः, प्रवहेतं, प्रवहेत, प्रवहेयं, प्रवहेव, प्रवहेम। आशीर्लिङि
प्रोह्यात् प्रोह्यास्तां प्रोह्यासुः प्रोह्याः प्रोह्यास्तं प्रोह्यास्त प्रोह्यासं प्रोह्यास्व प्रोह्यास्म लुङि प्रावाक्षीत् प्रावोढां प्रावाक्षुः प्रावाक्षीः प्रावोढं प्रावोढ प्रावाक्षं प्रावाक्ष्व प्रावाक्ष्म तदेव वः धातुः भ्वादौ यः पठितः तद्गता व्यवस्था स्मर्तव्या लुङि प्रावक्षत् प्रावक्ष्यतां प्रावक्ष्यन् प्रावक्ष्यः प्रावक्ष्यतं प्रावक्ष्यत प्रावक्ष्यं प्रावक्ष्याव प्रावक्ष्याम समीचीनम् अग्रे सूत्रं वर्तते परेर्मृषः इति व्याख्यायामपि अस्ति कथयति व्याख्याता परस्मै पदमिति शेषः नाम शेषात् करतरि परस्मै पदमित्यतः तदनुवृत्तेरिति भावः सम्यक् कथयति मृषत् तितिक्षायामिति दैवादिकस्य स्वरिते तत्त्वात् पदद्वये प्राप्ते अयं विधिः नाम परस्मैपदत्वमेव भवतु इति भावः तदाह परिमृश्यति इति सम्यक् कथयति चौरादिकस्यापि आधृषाद्वा इति निजभावे स्वरिते त्वे परस्मैपदमेव परिमर्शति इति भौवादिकस्य त्विति मूले उक्तं खलु भौवादिकस्य तु परिमर्शति मृषु सहने सेचने चेति भौवादिकस्य तु परस्मैपदित्वात् परिमर्शति इत्येव रूपं सिद्धम् अतोऽस्मिन् सूत्रे तस्य न ग्रहणमिति भावः एवं खलु इति अस्ति इह परेरिति योगं विभज्य वहेरपि इति केचित् कथयति इहेति परेरिति योगः विभज्यते परेः इति एकं मृषः इति अपरं वः इत्यनुवर्तते कुतः प्रादवः इत्यतः परेर्वहः परस्मैपदमित्यर्थः परिवहति इति भवति इत्यर्थः कथयति मृष इति योगान्तरं ततः परेः इत्यनुवर्तते परेः मृषः परस्मैपदम् इत्युक्तः अर्थः इति केचिदाहुः इत्यर्थः भाष्ये त्वयं योगो न दृश्यते भाष्ये अयं योगः नास्ति अस्तु तर्हि वयं मूले यानि क्रियापदानि सन्ति तेषां रूपाणि कथयामः मूले परिमृश्यति इति दैवादिकस्य परिमृशति इति च गणान्तरस्य रूपं प्रदत्तं वर्तते एवं खलु तर्हि रूपाणि कथयामः तितिक्षायां तत्र परिमृश्यति परिमृश्यतः परिमृश्यन्ति परिमृश्यसि परिमृश्यथः परिमृश्यथ परिमृश्यामि परिमृश्यावः परिमृश्यामः सम्यक् लिटि परिममर्ष परिममृषतुः परिममृषुः परिममर्षितः परिममृषत्थुः परिममृष परिममर्ष परिममृषिव परिममृषिम लुटि परिमर्षिता परिमर्षितारो परिमर्षितारः परिमर्षितासि परिमर्षितास्थः परिमर्षितास्थ परिमर्षितास्मि परिमर्षितास्वः परिमर्षितास्मः लृटि परिमर्शिष्यति परिमर्शिष्यतः परिमर्शिष्यन्ति परिमर्शिष्यसि परिमर्शिष्यथः परिमर्शिष्यथ परिमर्शिष्यामि परिमर्शिष्यावः परिमर्शिष्यामः लोटि परिमृश्यतु शनि परतः गुणः न भविष्यति एवं खलु लघुपदगुणः न भविष्यति शनः ङित्वात् सार्वधातुकमिति भावः परिमृश्यतु परिमृश्यतात् परिमृश्यतां परिमृश्यन्तु परिमृश्यतात् परिमृश्यतं परिमृश्यत परिमृश्याणि परिमृश्याव परिमृश्याम लङि पर्यमृश्यत् पर्यमृश्यतां पर्यमृश्यन् पर्यमृश्यः पर्यमृश्यतं पर्यमृश्यत पर्यमृश्यं पर्यमृश्याव पर्यमृश्याम विधिनी परिमृश्येत् परिमृश्येतां परिमृश्येयुः परिमृश्येः परिमृश्येतं परिमृश्येत परिमृश्येयं परिमृश्येव परिमृश्येम आशीर्लिङ्गि परिमृश्यात् परिमृश्यास्तां परिमृश्यासुः परिमृश्याः परिमृश्यास्तं परिमृश्यास्त परिमृश्यासं परिमृश्यास्व परिमृश्यास्म लुङि पर्यमर्षीत् पर्यमर्शिष्टां पर्यमर्शिषुः पर्यमर्षीः पर्यमर्शिष्टं पर्यमर्शिष्ट
पर्यमर्शिषं पर्यमर्शिष्व पर्यमर्शिष्म लृङि पर्यमर्शिष्यत् पर्यमर्शिष्यतां पर्यमर्शिष्यन् पर्यमर्शिष्यः पर्यमर्शिष्यतं पर्यमर्शिष्यत पर्यमर्शिष्यं पर्यमर्शिष्याव पर्यमर्शिष्याम इति इमानि अत्र रूपाणि भवन्ति। परिमर्शति इत्यादीनि अपि रूपाणि सन्ति खलु। तद् किमुक्तं नाम भौवादिकस्य तु परिमर्शति इति उक्तं खलु। व्याख्यायां तत्र एका पङ्क्तिः आगता खलु। अतः अस्मिन् सूत्रे तस्य न ग्रहणमिति। कुतः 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 पुनः पठामः एकं चौरादिकस्यापि आधृषाद्वा इति निजभावे स्वरिते त्वेपि परस्मैपदमेव परिमर्शति इति। अस्तु भौवादिकस्य तु इति मृषुसहने सेचने च भौवादिकस्य तु परस्मैपदित्वात् परिमर्शति इत्येव रूपं सिद्धम्। अतः अस्मिन् सूत्रे तस्य न ग्रहणमिति भावः। परन्तु मूले भौवादिकस्य तु परिमर्शति इति। नाम एवं सत्यं तत्र परिमर्शति इत्येव भवति। अतः तस्य अत्र ग्रहणं नास्ति। परन्तु तत्र चौरादिकस्य आधृषीयत्वात् नाम यस्मिन् पक्षे णिच् न भवति तस्यापि अत्र ग्रहणं वर्तते। अतः तत्र परिमर्शति इति भवति इति भावः। एवं खलु। एषा युक्तिः यद्यपि विचित्रा अस्ति, मूलं दृष्ट्वा तु एवं भाति यद् भौवादिकस्यापि अत्र ग्रहणं वर्तते इति। परन्तु तु ग्रहणसामर्थ्यात् तत्र स्वाभाव्येनैव परस्मैपदत्वं भवति इति भावः। अतः दैवादिकः चौरादिकश्च निजभावपक्षीयः धातुः अत्र ग्राह्यः इति भावः। अस्तु रूपाणि वदामः। परिमर्शति परिमर्शतः परिमर्शन्ति परिमर्शसि परिमर्शथः परिमर्शतः परिमर्शामि परिमर्शावः परिमर्शामः लिटि परिममर्श परिममृषतुः परिममृषुः परिममर्शिथ परिममृषतुः परिममृष उत्तमे परिममर्श परिममृशिव परिममृषिम लुटि परिमर्शिता परिमर्शितारौ परिमर्शितारः परिमर्शितासि परिमर्शितास्थः परिमर्शितास्था परिमर्शितास्मि परिमर्शितास्वः परिमर्शितास्मः लृटि परिमर्शिष्यति परिमर्शिष्यतः परिमर्शिष्यन्ति परिमर्शिष्यसि परिमर्शिष्यथः परिमर्शिष्यथः परिमर्शिष्यामि परिमर्शिष्यावः परिमर्शिष्यामः लोटि परिमर्शतु परिमर्शतात् परिमर्शतां परिमर्शन्तु परिमर्शतात् परिमर्शतं परिमर्शत परिमर्शाणि परिमर्शाव परिमर्शाम लङि पर्यमर्शत् पर्यमर्शतां पर्यमर्शन् पर्यमर्शः पर्यमर्शतं पर्यमर्शत पर्यमर्शं पर्यमर्शाव पर्यमर्शाम विधिनि परिमर्शेत् परिमर्शेतां परिमर्शेयुः परिमर्शेः परिमर्शेतं परिमर्शेत परिमर्शेयं परिमर्शेव परिमर्शेम आशीर्लिङि परिमर्श्यात् परिमर्श्यास्तां परिमर्श्यासुः परिमर्श्याः परिमर्श्यास्तं परिमर्श्यास्त परिमर्श्यासं परिमर्श्यास्व परिमर्श्यास्म लुङि पर्यमर्शीत् पर्यमर्शिष्टां पर्यमर्शिषुः पर्यमर्शीः पर्यमर्शिष्टं पर्यमर्शिष्ट पर्यमर्शिषं पर्यमर्शिष्व पर्यमर्शिष्म लृङि पर्यमर्शिष्यत् पर्यमर्शिष्यतां पर्यमर्शिष्यन् पर्यमर्शिष्यः पर्यमर्शिष्यतं पर्यमर्शिष्यत पर्यमर्शिष्यं पर्यमर्शिष्याव पर्यमर्शिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे तत्र योगविभागचर्चया परिवहति इत्यपि भवति इति केचित् इति केषाञ्चन मते खलु। अस्तु तेषामपि मतम् अत्र आदृतं भवतु इति कृत्वा तेषां मते अपि अत्र रूपाणि वदामः। तत्र लटि परिवहति परिवहतः परिवहन्ति परिवहसि परिवहतः परिवहतः परिवहामि परिवहावः परिवहामः लिटि पर्युवाह पर्यूहतुः पर्यूहुः पर्युवहितः पर्यूहतुः पर्यूह पर्युवाह पर्युवः पर्यूहिव पर्युहिम लुटि पर्यवोढः क्षन्तव्यः परिवोढः परिवोढारो परिवोढहारः परिवोढहासि परिवोढहास्तः परिवोढहास्थः परिवोढहास्मि परिवोढहास्वः परिवोढहास्मः दृटि परिवक्ष्यति परिवक्षतः परिवक्ष्यन्ति परिवक्ष्यसि परिवक्षथः परिवक्षतः परिवक्ष्यामि परिवक्ष्यावः परिवक्ष्यामः लोटि परिवहतु परिवहतात् परिवहतां परिवहन्तु परिवह परिवहतात् परिवहतं परिवहत परिवहानि परिवहाव परिवहाम लङि
पर्यवहत् पर्यवहतां पर्यवहन् पर्यवहः पर्यवहतं पर्यवहत पर्यवहं पर्यवहाव पर्यवहाम विधिलिङ्गि परिवहेत् परिवहेतां परिवहेयुः परिवहेः परिवहेतं परिवहेत परिवहेयं परिवहेव परिवहेम आशीलिङ्गि पर्युह्यात् पर्युह्यास्तां पर्युह्यासुः पर्युह्याः पर्युह्यास्तं पर्युह्यास्त पर्युह्यासं पर्युह्यास्व पर्युह्यास्म लुङि पर्यवाक्षीत् पर्यवोढां पर्यवाक्षुः पर्यवाक्षीः पर्यवोढं पर्यवोढः पर्यवाक्षं पर्यवाक्ष्व पर्यवाक्ष्म लुङि पर्यवक्षत् पर्यवक्षतां पर्यवक्षन् पर्यवक्षः पर्यवक्षतं पर्यवक्षत पर्यवक्षं पर्यवक्ष्याव पर्यवक्ष्याम इति एतत् सूत्रगतः विशेषः भवति व्याङ् परिभ्रमः इत्यतः आरभ्य अग्रिमे पाठे पठिष्यामः अद्यतनपाठः अत्रैव उपसंह्रियते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्तिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथिताः सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च अस्माकं क्रमे तिङन्ते परस्मैपदप्रकरणस्य प्रथम एष पाठः सम्पन्नताङ्गतः नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः